मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। इदानीं पठन्तु कुतः पाठः? भवान् एव। ज्ञातिधनवाचिनस्त्विति ताच्छील्येनिना ज्ञातिधनयोरपि आत्मीयत्वं पुरस्कृत्य प्रवृत्तौ सर्वनामता अस्त्येवेति ध्वनयति। एतदर्थमेव हि सूत्रे आख्याग्रहणं कृतम्। इदमस्ति सूत्रमस्ति स्वमज्ञातिधनाख्यायां। स्वम अज्ञातिधनाख्यायां स्वशब्दस्य ज्ञाति अज्ञाति धनाख्यायां विद्यमानस्य स्वशब्दस्य सर्वनाम संज्ञा जसि परे वा स्यात् इति सूत्रस्य अर्थः। स्वशब्दस्य चत्वारः अर्थाः सन्ति। स्वशब्दस्य आत्मा, आत्मीय, ज्ञाति, धनम इति एते चत्वारः अर्थाः स्वशब्दस्य वर्तन्ते। तर्हि ज्ञातौ अर्थे यः स्वशब्दः अथ च धने अर्थे धनाख्यायां यो हि स्वशब्दः तस्य सर्वनाम संज्ञा न भवति। तथा च आत्मनि अर्थे आत्मार्थस्य वाचकः यो शब्दः यो हि स्वशब्दः अथ च आत्मीयस्य वाचकः यो हि स्वशब्दः तस्य जसि परे सर्वनामता वा स्यात् सर्वनाम संज्ञा विकल्पेन भवति इति सूत्रस्य अर्थः। तर्हि स्वे स्वाह इति स्वशब्दात् सर्वनाम संज्ञा स्व इत्यस्य जायते। आत्मा रूपार्थस्य यदा बोधकः आत्मीयार्थस्य बोधकः यदा स्वशब्दः तदानीं तस्य सर्वनाम संज्ञा सर्वनामतायां जसि प्रत्यय परे जसः सि इत्यनेन विकल्पेन यतो हि सर्वनाम संज्ञा जसि परे विकल्पेन जसस्थानिक सी कर्तव्यतायां विकल्पेन सर्वनाम संज्ञा यदा सर्वनाम संज्ञा तदा जसः सि इत्यनेन सी इति आदेशः गुणे कृते सति स्वे इति रूपं यदा सर्वनामता न तदानीं स्वा इति रूपं। तस्वे स्वा आत्मा आत्मीयो वा आत्मीयः आत्मानो वा इत्यर्थः वर्तते। स्वे स्वा आत्मनि अर्थे आत्मानः स्वे स्वा अर्थात आत्मानः आत्मीयः इत्यर्थो वर्तते। ज्ञाति धनवाचिनस्तु दीक्षितः मूले परम सिद्धांत कौमुद्यां परम मूले लिखति। सिद्धांत कौमुद्यां अर्थात परम मूले लिखति श्रीमान भट्टोजी दीक्षितः ज्ञाति धनवाचिनस्तु स्वा इत्येव। ज्ञाति धनवाचिनस्तु अर्थात ज्ञाति वाचकः यो हि स्वशब्दः अथ च धन रूपार्थवाचकः यो हि स्वशब्दः तस्य सर्वनाम संज्ञा न भवति अज्ञाति धनाख्यायाम इति पर्युदासात्। अज्ञाति धनाख्यायाम इति पर्युदासात् तावत् स्वशब्दस्य सर्वनाम संज्ञा ज्ञातौ अर्थे अथ च धने अर्थे सर्वनाम संज्ञा न भवति। सर्वनाम संज्ञा न भवति तर्हि स्वा इत्येव रूपं भवति। स्वा ज्ञातयः धनानि वा इत्यर्थः। ज्ञातयः अर्थात् धनानि इत्यर्थः। धन रूपः अर्थः स्वा इत्यस्य वर्तते। स्वा ज्ञातयः धनानि वा इत्यर्थः। बुद्धम् एतत् सर्वं। ज्ञाति धनवाचिनस्तु स्वा इत्येव इति तावत् अवतरणमादाय इति सिद्धांत कौमुद्यां यत् लिखितं तदाधारीकृत्य श्रीमान भट्टोजी दीक्षितः मनोरमायां लिखति कि अत्र ऋणि प्रत्ययान्तः ज्ञाति धनवाचिनस्तु ऋणि प्रत्ययान्तस्य प्रयोगः कृतः। तर्हि ज्ञातिश्च धनञ्च इति ज्ञाति धने वक्तुं
शीलम अस्य इति ज्ञाति धन वाची ते ज्ञात धन वाचिनः ज्ञाति धन वाचिनः ज्ञाति धन वाचिनः स्वशब्दः सर्वनाम संज्ञको न भवति। तो ज्ञाति ज्ञातवर्थे तथा च ज्ञातवर्थे अथ च धने धन रूपे अर्थे सर्वनाम संज्ञा न भवति तेन स्व इत्येव ज्ञातयो अर्था वा इति तावत् ऋण्यन्तस्य प्रयोगः कृतः। इदानीं मनोरमायां लिखति एकवारं पुनः पठतु किं लिखितं। ताच्छील्येनिना ज्ञातिधनयोरपि आत्मीयत्वं पुरस्कृत्य प्रवृत्तौ सर्वनामता अस्त्येवेति ध्वनयति। इदं ध्वनयति कि ज्ञाति यथा आत्मीयत्वेन यदा यदा धनम् अस्माकं पार्श्वे अस्ति धनम् अस्माकं पार्श्वे विद्यते तर्हि तत् धनम् आत्मीयं धनमस्ति। तत् धनं कस्य आत्मीयस्य एतत् धनं मम तावत् पार्श्वे एतत् धनमस्ति कस्य आत्मीयं धनं न एतत् धनम् आत्मीयमस्ति। तर्हि आत्मीय धनरूपः अर्थः आत्मीयत्वेन अपि आगच्छति। आत्मीयत्वेन धनरूपः अर्थः यदा बुध्यते आत्मीयत्वेन यदा धनरूपः अर्थः बुध्यते बुद्धम् आत्मीयत्वेन ज्ञातरूपः अर्थः मम पार्श्वे ज्ञाति यदस्ति ज्ञाति या अस्ति ज्ञानं यदस्ति तर्हि सा ज्ञाति आत्मीया ज्ञाति आत्मीयत्वेन ज्ञातिरूपः अर्थः यदि बोध्यते आत्मीयत्वेन ज्ञातिरूपार्थस्य बोधः भवितुमर्हति। आत्मीयत्वेन धनरूपस्य अर्थस्यापि बोधो भवितुमर्हति। आत्मीयत्वेन यदा धनरूपस्य अर्थस्य बोधः आत्मीयत्वेन यदा ज्ञातरूपस्य अर्थस्य बोधः तदानीं तस्य सर्वनाम संज्ञा भवति। स्वे स्वा इति रूपद्वयं भवति। यदा धनत्वेन धनरूपार्थस्य बोधः यदा ज्ञातित्वेन ज्ञातरूपार्थस्य बोधः तदानीं तस्य सर्वनाम संज्ञा न भवति। बुद्धम् एतत् किं मया उच्यते किं वक्तुमिच्छति ऋणी प्रत्ययान्त प्रयोगः कृतः तेन बुध्यते कि ज्ञातिश्च धनञ्च इति ज्ञाति धने वक्तुं शीलम् अस्य इति विग्रहे कृते सति ज्ञाति धन वा ते ज्ञाति धने या एषां ज्ञाति धने वक्तुं शीलम् एषाम् इति ज्ञाति धन वाचिनः। तर्हि ज्ञाति धन वाचिनः ऋणी प्रत्यय अर्थात जस्य स्वभावः अस्ति स्वभावः अर्थात धनत्वेन धनरूपार्थस्य बोधः धनत्वे आत्मीयत्वेन धनरूपस्य अर्थस्य बोधश्चेत् सर्वनाम संज्ञा भवति। धनत्वेन धनरूपस्य अर्थस्य बोधः चेत् तदानीं सर्वनामता न भवति। बुद्धम् एतत् आत्मीयत्वेन ज्ञातरूपस्य अर्थस्य बोधश्चेत् सर्वनाम संज्ञा भवति। ज्ञातित्वेन ज्ञातरूपार्थस्य यदा बोधः तदानीं सर्वनामता न भवति। बुद्धम् एतत् एतदेव तावत् ऋणी प्रत्ययान् एतदर्थमेव तावत् ऋणी प्रत्ययान्त प्रयोगः कृतः। एतदर्थमेव आख्याग्रहणं कृतमस्ति। एतदर्थमेव स्वमज्ञातिधनाख्यायाम् अर्थात ऋणी प्रत्ययान्तस्य यः अर्थः तावत् कृतः स च अर्थः आख्याग्रहण सामर्थ्यात् कृतः। अर्थात ज्ञाति आख्या नाम यदा भविष्य आख्या शब्दस्य नाम अर्थ ज्ञात्याख्यायां ज्ञाति नामनि तथा च धनाख्यायां धन नामनि धन नाम यदा भविष्यति अर्थात धनत्वेन धन भविष्यति धन नाम भविष्यति अर्थात धनत्वेन धनस्य बोधः ज्ञात्याख्या मने ज्ञातित्वेन यदा ज्ञाते बोधः तदानीं सर्वनाम संज्ञा न भवति। अतएव काशिकाकारेण एकम् उदाहरणं दत्तं अस्य धनाख्या अस्य उदाहरणं किं ज्ञाति धनवाचिनस्तु
ज्ञाति धनवाची ज्ञाति धनाख्यायाम इति किमर्थम तदानीं प्रभूता स्वाह न भुज्यन्ते प्रभूता स्वा न भुज्यन्ते प्रभूता स्वा न भुज्यन्ते अर्थात प्रभूतानि धनानि न भुज्यन्ते धनानि सन्ति एतदस्ति एतद् भुज्यते किं न भुज्यते प्रभूतानि स्वान् प्रभूता स्वा न भुज्यन्ते प्रभूतानि धनानि न भुज्यन्ते इत्यर्थः अतएव तावत् तत्र धनत्वेन बोधः वर्तते कि धनम् अस्ति धनत्वेन स्वे गावः स्वा गावः गौ अपि तत्तु धनमस्ति गौ अपि तु धनमस्ति गौ धनम अस्ति तर्हि गविरूपे अर्थे यदा तदपि धनम तर्हि धनाख्या तु जायते उच्यते नहीं धनाख्या नास्ति तत्र तावत् आत्मीयत्वेन गोरूपार्थस्य बोधः आत्मीया गौ इत्यर्थः तर्हि स्वे स्वा गावः इति रूपद्वयं भवति यदा गोरूपः अर्थः तदानीं स्वशब्दस्य गोधनरूपः अर्थः तत्र आत्मीयत्वेन गोः बोधो भवति अस्मात् कारणात् तत्र विकल्पेन सर्वनाम संज्ञा भवति स्वे स्वा आत्मा आत्मीया स्वे स्वा गावः स्वे पुत्राः स्वे स्वा पुत्राः पुत्रमपि तु धनमस्ति पुत्रमपि धनं तर्हि धनाख्या तु अस्ति धनाख्यायां सत्यामपि धनत्वेन तावत् पुत्ररूपार्थस्य बोधन न कारयति स्वशब्देन पुत्ररूपार्थस्य बोधो न जायते अपितु आत्मीयत्वेन बोधो जायते पुत्रस्य अतः स्वे पुत्राः स्वापुत्राः स्वे गावः स्वा गावः यथा गौ अर्थः भवति यथा पुत्ररूपः अर्थः भवति पुत्रधनरूपः अर्थः तदानीम् आख्या नास्ति धन इति तावत् धनाख्या धन रूपम नाम नास्ति अस्मात् कारणात् तत्र विकल्पेन सर्वनाम संज्ञा भवति तथा च यदा स्वा प्रभूता स्वा न भुज्यन्ते प्रभूतानि धनानि न भुज्यन्ते इत्यर्थः इप्सितः इष्टः वर्तते तदानीं तावत् सर्वनाम संज्ञा न भवति इति एतत् सर्वं बुद्धौ आदाय आख्याग्रहणं कृतम् आख्या शब्दस्य यः अर्थः तमर्थमादाय भट्टोजि दीक्षितेन श्रीमता भट्टोजि दीक्षितेन सिद्धांत कौमुद्यां लिखितं ज्ञाति धनवाचिनस्तु स्वा इत्येव बुद्धमेतत् स्पष्टमस्ति अग्रे चलामः सर्वैः बुद्धं पृष्ठभागे बुद्धं सर्वैः किं बुद्धं वदतु पृष्ठभागे वदतु किं बुद्धं पृष्ठतः कश्चन वदेत् पृष्ठभागात् कश्चन वदेत् तदानीम् अग्रे चलामः किं बुद्धं अरे वदतु नाम न आगच्छति बुद्ध सुमिता भवान् वदतु किं बुद्धं आख्याग्रहण सामर्थ्यात् ज्ञाति धन वाची न श्रूयते सम्यक् इति मन्ये न शृण्वन्ति सम्यक् श्रोतुं शुश्रूषा नास्ति भवतां समेषां पृष्ठभागे ये सन्ति ततः अग्रे ज्ञाति स्वशब्दस्य अर्थः जायते तदा सर्वनाम संज्ञा भवति यदि ज्ञातित्वेन धनत्वेन ज्ञाति धन शब्दस्य अर्थः जायते तदा सर्वनाम संज्ञा न भवति प्रेमकान्त अग्रे गच्छतु भवतः अग्रे च अस्ति नहीं भवतः अग्रे एनं भवान् वदतु यदा सर्वशब्दस्य यदा स्वशब्दस्य ज्ञातित्वेन धनत्वेन च यदा अर्थः बुध्यते तदा तस्य सर्वनाम संज्ञा न भवति यदा अन्य अर्थः भवति चेत् तदा सर्वनाम संज्ञा तस्य भविष्यति
अग्रे इदानीम् अग्रे अग्रे आगच्छति अथवा बालिकासु बालिकासु अस्ति बालिकासु कश्चन वदेत् पृष्टे भवती एव वदतु स्वशब्दस्य सर्वनामता न भवति। पुनः पृच्छन्तु स्वशब्दस्य सर्वनामसंज्ञा यदा तदा न भवति यदा तस्य अर्थः आत्मीयेन गृह्यते। आत्मीयत्वेन गृह्यते चेत् भवति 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 यदि धन ज्ञातिधन यदि ज्ञातिधन इत्येन बुध्यते तर्हि न भवति। पुनः पृष्ठभागे यच्छन्तु तत् स्वशब्दस्य प्रायः चत्वारः अर्थाः वर्तन्ते। तेषु आत्मा आत्मीय इत्यनयोः अर्थयोः तु सर्वनामसंज्ञा भवत्येव। यदा धन अर्थः वा धन अर्थः ज्ञातिरूप अर्थः भवति तदा तेषां सर्वनामसंज्ञा न भवति। इत्यत्र सूत्रे आख्याग्रहणं कृतम् इति ग्रहणम् इति सर्वं बुद्धौ समुपस्थाप्य आचार्येण लिखितमस्ति। ज्ञातिधनवाचनस्तु स्वाह इत्येव। यतोहि यदा स्वशब्दस्य आत्मीयत्वेन तस्य अर्थः बुध्यते चेत् तस्य तु सर्वनामसंज्ञा भवत्येव। परञ्च यदा ज्ञातित्वेन धनत्वेन तस्य अर्थः स्वीक्रियते चेत् तदा स्वशब्दस्य सर्वनामसंज्ञा न भवति। एतत् सर्वं बुद्धौ आदाय भट्टोजीदीक्षितेन आख्याग्रहणस्य इत्यस्य अर्थः कृतः ज्ञातिधनवाचनस्तु स्वाहा इत्येव। साधुक्तम् एवं वक्तव्यं सर्वैः। एकवारं करतलध्वनितः उत्साहं वर्धयामः। एवमेव वक्तव्यं। इदानीम् अग्रे पठतु भवान् पठतु। तर्हि एतत् जातं किम् अवगतं यत् अवगतं ततः अग्रे पठितव्यं। न अवगम्यते तर्हि पुनः पठन्तु। यत् अवगम्यते एकवारं मैक् अत्र आगच्छेत् तर्हि अग्रे चलामः। तथा एव पठतु भवान् एव पठतु। किं यत् अवगतं तदनन्तरं जन्नावगतं तर्हि पुनः पठितव्यम्। अन्तरं बहिर्योगोपसंज्ञानयोः। अच्छा इदम् आगतम्। एतत् पूर्वम् इतः पूर्वं यद् आसीत् तत् अवगतं सर्वैः अवगतं। इदानीम् अन्तरं बहिर्योगोपसंज्ञानयोः इति सूत्रम् आगतम्। अन्तरं बहिर्योगोपसंज्ञानयोः इति सूत्रस्य अर्थः अन्तरशब्दस्य बहिर्योगे उपसंज्ञाने च अर्थे जसि परे सर्वनामसंज्ञा वा भवति विकल्पेन भवति इति सूत्रस्य अर्थः। कस्मिन् अर्थे बहिर्योगोपसंज्ञानयोः। बहिर्योगश्च बाह्येन योगः बहिर्योगः बहिर्योगश्च उपसंज्ञानञ्च तयोः बहिर्योगोपसंज्ञानयोः। बहिर्योगोपसंज्ञानयोः अर्थयोः अंतरशब्दस्य सर्वनामता जसि वा स्यात् जसि विकल्पेन भवति इति सूत्रस्य अर्थः। उत्तरम् उदाहरणं भवति। उदाहरणमस्ति अन्तरे अन्तरा वा गृहाः। अन्तरशब्दस्य यदा बाह्य अर्थः अर्थात् बाह्यरूप बहिर्योगः अस्ति। बहिर्योग इत्यस्य अनावृतः इत्यर्थः। अनावृतः देशः बहिर्योगः। कश्चन देशः अस्ति यथा अयं ग्रामः अयं तावत् ग्रामपदार्थः। इतः आरभ्य एतत् पर्यन्तम् इदम् आरभ्य एतत् पर्यन्तं ग्रामपदार्थः। तर्हि इतस्मात् परम् अपरः ग्रामः अस्ति। तर्हि अयं यो हि ग्रामः अस्ति अस्य बहिर्भागे चाण्डालादीनां गृहाः सन्ति। स च ते गृहाः अनावृतदेशत्वेन वर्तते। ग्रामस्य अवयवाः यद्यपि सन्ति ते गृहाः अपि ग्रामस्य अवयवाः वर्तन्ते। तथापि बहिर्योगः वर्तते। अनावृतः देशः अनावृतः आच्छादितः नास्ति। तथा भूतः बाह्याः गृहाः सन्ति। चाण्डालादीनां गृहाः प्रायः ग्रामे एवं दृश्यते यत् तावत् ये चाण्डालादीनां गृहाः भवन्ति ते बहिर्भवन्ति। अतः ते गृहाः तावत् तेषां गृहाणां
बहिर्योगः वर्तते। अतः तस्मिन् स च अर्थः यदि विद्यते तदानीम् अंतरे अंतरा वा गृहा इत्यर्थः। बहिर्योगः अनावृतः देशः इति उच्यते। बुद्धम् एकः एकस्तावत् अर्थः। बहिर्योगः इत्यस्य एकः अर्थः मया प्रतिपादितः। एकः अर्थः कः? हाँ, अनावृतः देशः, ज आवृतः नास्ति। यदा बहिर्योगः इत्यस्य बाह्येन योगः बहिर्योगः इति व्युत्पत्त्या अर्थं वयं स्वीकुर्मः तदानीं बहिर्योग बाह्येन योगः कस्य वर्तते? बाह्येन योगः अंतस्था जे गृहाः सन्ति तेषां वर्तते। बाह्या जे सन्ति ततः आच्छादिता गृहाः सन्ति, अंतर्भूता गृहाः। अर्थात एतत् अत्र बाह्या गृहा चंडालादीनां गृहा, अत्र तावत् क्षत्रियादीनां गृहा ब्राह्मणादीनां गृहा अत्र सन्ति। तर्हि तत् बाह्येन योगः वर्तते। बाह्येन अर्थात् आवृतः अस्ति, स च आवृतः देशः उच्यते। स च अनावृतः देशः नहीं। बाह्येन योगः अन्तरीय अभ्यन्तरा गृहा इत्यर्थः। तर्हि बहिर्योगः इत्यस्य अर्थद्वयं भवितुमर्हति। अनावृतः देशः चाण्डालादीनां गृहा अपि भवितुमर्हन्ति, अथ च बहिर्योग इत्यस्य ब्राह्मणादीनां गृहा अपि भवितुमर्हन्ति। अतः एतत् सर्वं बुद्धवादाय उच्यते अंतरे अंतरा वा गृहा, सामान्य गृहा इत्यर्थः। गृहा इति अत्र यत् दत्तं न तत् सामान्य गृहा, माने ग्रामे विद्यमाना यावन्त गृहाः सन्ति तेषां समेषां गृहाणां बोधो जायते। अर्थात् अनावृतः देशश्चेत् तर्हि तेषां गृहा, यदि आवृतः देशः माने अभ्यन्तरा गृहा यदि उच्यन्ते ब्राह्मणादीनां गृहा तर्हि बाह्येन योगः व्युत्पत्त्या सोऽपि अर्थः आगच्छति। अतः सर्वे गृहा इति अंतरे अंतरा वा गृहा इत्यत्र सर्वनाम संज्ञा भवति। जसः सी इत्यनेन सी आदेशः, अंतरे इति रूपं यदा सर्वनामता न भवति तर्हि अंतरे अंतरा वा गृहा इत्यर्थो जायते। बुद्धम् एतत् बाह्य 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 अर्थात् एकः अनावृतः देशः, द्वितीयश्च बाह्यः देशः। बाह्य अर्थात् बाह्येन युक्तः देशः, आभ्यन्तरः देशः इत्यर्थः। बाह्य अर्थात् आभ्यन्तरः देशः, आवृतः देशः, अनावृतः देशः न इति द्वितीय अर्थः। बुद्धं बाह्य अनावृतः देशः इत्यपि भवितुमर्हति। अनावृतः देशः बहिर्योगः, बहिर्योगेन अनावृतः देशः गृह्यते। अथ च अभ्यन्तरा गृहा अपि बहिर्योगेन आगच्छन्ति। तर्हि तदर्थं तावत् द्वितीय अर्थः स्वीकृतः इति। एतत् सर्वम् आदाय श्रीमता भट्टोजिदीक्षितेन मूले परममूले अर्थात् सिद्धान्तकौमुद्यां लिखितम् अंतरे अंतरा वा गृहा अर्थात् ग्रामस्य सर्वावयवावच्छेदेन विद्यमाना गृहा इत्यर्थः। एवं अर्थः कर्तव्यः। हम सर्वे गृहा इत्यर्थः। बाह्य इत्यस्य बाह्य इत्यनेन बहिर्योगः उच्यते। बहिर्योगः अर्थात् बाह्य, बाह्य अर्थात् बाह्य अर्थात् बहिःशब्दात् स्यय प्रत्यय कृते सति बाह्य इति रूपं सिद्धं भवति। बहिःशब्दात् स्यय सति बाह्य माने बहिषः भावः बाह्य इत्यर्थः। तो बहिषः भावः तो बहिषः भावः कुत्र विद्यते? आवृत्ते देशे भी विद्यते, बाह्येन योगे इति विग्रहे कृते सति। तो बहिर्योग इत्यस्य बाह्य अर्थात् अभ्यन्तरोऽपि अर्थः, अभ्यन्तरोऽपि अर्थः कर्तुं शक्यते इति धिया बाह्य उच्यते। एकः अस्ति अनावृतः देशः, एकः उच्यते आवृतः देशः। बाह्येन आवृतः देशः उच्यते। बुद्धं? हाँ, बहिर्योग इत्यनेन अनावृतः देशः इत्यपि अर्थः आगच्छति। यो हाँ गृह्यते। आम्, तदेव पठतु। तस्य आवृतप्रदेशे सति आवृतप्रदेशे
एक बार मूलं पठन्तु। मूलं पठतु किं लिखति। अंतरम बहिर्योगोपसंज्ञानयोः एतत् बुद्धम् अंतरे अंतरावा गृहा बाह्या गृहा इत्यर्थः। बाह्या गृहा इत्यनेन अभ्यन्तरा गृहा अच्छ चाण्डालादीनां गृहा अनावृताः देशाः ये सन्ति तेषां समेषां बोधो भवति इति तावत् अस्ति तात्पर्यम्। एतत् अवश्यम् अवगन्तव्यम्। आम्। बहिः इति अनावृतो देशो बाह्यं चोच्यते। बाह्यं च उच्यते। बहिः इत्यस्य अर्थद्वयम्। एकः अर्थः अनावृतः देशः। अनावृतः देशः अर्थात् आवृतः नास्ति। यथा चाण्डालादीनां गृहाः ये सन्ति अनावृताः देशाः सन्ति। बुद्धं तत् यदा बाह्येन योगः इति व्युत्पत्तिं कृत्वा बाह्येन योगः तर्हि आभ्यन्तरा गृहा इत्यपि अर्थः भवितुमर्हति। बाह्येन योगः कस्य अभ्यन्तरस्य। अस्माकम् एतदस्ति अभ्यन्तरं वस्तु एतदस्ति अभ्यन्तरं वस्तु अस्य अनेन साकं योगः कस्य अस्य बाह्येन योगः। बुद्धम् एतत् बाह्येन योगे अस्य किन्तु वस्त्रे अर्थे तावत् बहिर्योग शब्दः रूढः नास्ति, गृहे अर्थे रूढः अस्ति। अतः गृहे अर्थे तावत् बहिर्योग शब्दः रूढः अस्ति, योगरूढः वर्तते। अतः योगरूढ्या गृहा एव उच्यन्ते। बहिर्योग शब्देन गृहा एव उच्यन्ते, वस्त्रादीनि न उच्यन्ते। कथं वस्त्रादीनि न उच्यन्ते? बाह्येन योगः तु अत्रापि अस्ति। अन्तरीयं यद् वस्त्रमस्ति तत्रापि तु बहिर्योगः विद्यते। बाह्येन योगः बाह्यमिदं वस्त्रम् अनेन साकं योगमस्ति अस्य वस्त्रस्य। तदानीम् उच्यते अयि भो वस्त्रादिरूपे अर्थे तावत् बहिर्योग शब्दस्य वस्त्रादिरूपे अर्थे तावत् ग्रहणं कर्तुं न शक्यते। वस्त्रादिरूप अर्थः बहिर्योग शब्दस्य भवितुं न शक्यते योगरूढत्वेन। यतो योगरूढी क्रियते। यदा अच प्रत्याहारः अस्ति, प्रत्याहार शब्दः योगरूढः। अन्यथा अ इत्यनेनापि तु अष्टादश वर्णाः उच्यन्ते संक्षिप्य, तर्हि योगरूढः अस्ति। तो रूढत्वमपि वर्तते। अतः अक्षु एव माने ये प्रत्याहाराः सन्ति 140 तेषु एव तावत् प्रत्याहार शब्दः योगरूढः विद्यते। तद्वत् अत्रापि गृहे अर्थे एव बहिर्योग शब्दः रूढो विद्यते। बुद्धम् एतत्। यदि कथम् अयमर्थः स्वीक्रियते, जिज्ञासा गच्छति न कि अयमर्थः कथं वस्त्रादिरूप अर्थः कथं स्वीकर्तुं न शक्यते। बाह्येन योगः इदं तावत्। तदर्थमुक्तं कि उपसंज्ञान ग्रहण सामर्थ्यात्। उपसंभाभाष्यकारेण एतदेव विचार्यते कि उपसंज्ञान ग्रहणमनर्थकं बहिर्योगेन कृतार्थत्वात्। महाभाष्यस्य पंक्ति अस्ति। महाभाष्यकारः ब्रूते महाभाष्ये कि उपसंज्ञान ग्रहणं किमर्थम्? उपसंज्ञान शब्दस्य वस्त्राणि इत्यर्थः। उपसंज्ञान शब्दस्य इदमपि वस्त्रम् इदमपि अन्तरीयं यद् वस्त्रम् उत्तरीयं यद् वस्त्रम् आच्छाद्यते। एतदपि तावत् अन्तर्शब्दस्य अर्थः वर्तते। अन्तरीयं यद् वस्त्रमस्ति तदपि उपसंज्ञान शब्दस्य अर्थः। किन्तु उपसंज्ञान शब्दस्य उपसंज्ञान ग्रहणम् अनर्थकं बहिर्योगेन कृतार्थत्वात्। बाह्य अनावृतः अपि अस्ति, आवृतः अपि अस्ति, आवृतः उपसंज्ञान ग्रहणम् अनर्थकम्। बुद्धम् एतत्। उपसंज्ञान ग्रहणस्य इदमेव प्रयोजनं यत् बहिर्योग शब्दः गृहेषु अर्थेषु एव शक्तम् उपसंज्ञान ग्रहण सामर्थ्यात्। बुद्धम् एतत्। तदेव एतत् सर्वं बुद्धवादाय दीक्षितेन तावत् इदमेव रहस्यमादाय दीक्षितेन अंतरे अंतरावा गृहा इत्युक्तम्। अंतरे अंतरावा गृहा न वस्त्राणि इत्यर्थः तावत् न कृतम्। बुद्धम् एतत्। अंतरे अंतरावा गृहा इत्यर्थः। उपसंज्ञान शब्दस्य उदाहरणमस्ति अंतरे अंतरावा शाटकाः। उपसंज्ञान शब्दस्य शाटक अर्थः अस्ति शाटकाः। बुद्धम् एतत्। बहिर्योगस्य अर्थः नास्ति। अंतरे अंतरावा गृहा इति बहिर्योगस्य उदाहरणं। बहिर्योग इत्यस्य उदाहरणं किम्? उपसंज्ञान अर्थस्य किम् उदाहरणं?
पृथक् पृथक् अतीव अस्ति नहीं वस्त्रे। हाँ तर्हि अग्रे पठन्तु। बुद्धम् एतत् हाँ उपसंज्ञान शब्दस्य अर्थः बोधव्यः। उपसंज्ञान शब्दस्य इदम् अयम् अर्थः। उपसंज्ञान शब्दस्य अर्थः बहिर्योग इत्यस्य अर्थः अवगतः। अनावृतः आवृतः, आवृतागृहा अनावृतागृहा, ग्रामस्य आवृतागृहा अनावृतागृहा इति उभयात्मका गृहा बहिर्योग इत्यस्य अर्थः। उपसंज्ञान शब्दस्य कः अर्थः? तर्हि उपसंज्ञान शब्दस्य व्युत्पत्ति द्वयं क्रियते। उपसंवीयते अनेन इति उपसंज्ञानम्, उपसंवीयते अनेन इति उपसंज्ञानम्। अत्र तावत् करणे अर्थे लुट् प्रत्ययः। उपसंज्ञानम् इत्यत्र करणे उपसंवीयते अनेन इति व्युत्पत्तिः क्रियते। अनेन इति व्युत्पत्तिः क्रियते तर्हि करणे अर्थे लुट् प्रत्ययः। कस्मिन् अर्थे लुट् प्रत्ययः? करणे अर्थे लुट् प्रत्ययः। उपसंवीयते इत्यस्य आच्छाद्यते अनेन। उपसंवीयते अर्थात् आच्छाद्यते, अनेन या येन तद उपसंज्ञानम्। तद उपसंवीयते केन? अनेन उपसंवीयते। आतपः यदि आगच्छति तर्हि तावत् आच्छादनं क्रियते। उपसंवीयते अनेन, उपसंवीयते, उपसंवीयते अनेन उत्तरीयम् इत्यर्थः। इदम् उत्तरीयं बाह्यं यद् वस्त्रमस्ति, एतद् बाह्यं वस्त्रं यदस्ति करणव्युत्पत्त्या यदा अर्थं स्वीकुर्मः तदानीं बाह्येन योगः यस्य वस्त्रस्य वर्तते, बाह्यं यद् वस्त्रमस्ति तद् वस्त्रं करणव्युत्पत्त्या तद् वस्त्रं तद् वस्त्ररूपः अर्थः तावत् उपसंज्ञान शब्दस्य भवति। बुद्धम् एतत् सर्वैः बुद्धं। करणव्युत्पत्त्या एतद् वस्त्रम् उपसंज्ञान शब्दस्य वर्तते। किन्तु उपसंज्ञान शब्दे कर्मणि अर्थे अपि लुट् प्रत्ययः बाहुल्कात्। उपसंवीयते यत्तत् उपसंज्ञानम्, उपसंवीयते यत्तत् इति कर्म व्युत्पत्ति अस्ति। करण व्युत्पत्ति का और कर्म व्युत्पत्ति का उपसंवीयते आच्छाद्यते यत्। आच्छाद्यते किं किं मया एतत् तावत् निष्कास्य आगन्तुं शक्यते कक्षायां? न, एतत् निष्कास्य तु कक्षायाम् आगन्तुं न शक्यते। तर्हि उपसंवीयते एतत् आच्छाद्यते। आच्छाद्यते किम्? अन्तरीयं चेत् वस्त्रमस्ति, अन्तरीये अन्तस्थभागे यानि वस्त्राणि सन्ति तेषां वस्त्राणां कृते कर्म व्युत्पत्त्या उपसंज्ञान शब्दस्य तेषु अन्तरीयेषु वस्त्रेषु उपसंज्ञान शब्दस्य प्रयोगः कर्म व्युत्पत्त्या भवति। कर्म व्युत्पत्त्या बाह्यं यत् वस्त्रमस्ति कर्म तेषां वस्त्राणां बुद्धमेतत्। कर्ण व्युत्पत्ति अपि स्वीक्रियते, कर्म व्युत्पत्ति अपि स्वीक्रियते। अतः अंतरे अंतरा वा साटकाः, अंतस्था यदि वस्त्राणि तावत् उच्यन्ते तदर्थमपि विकल्पेन सर्वनाम संज्ञा भवितुमर्हति। शाटिका तु बाह्य वस्त्रमस्ति तर्हि तस्मिन् अर्थे अपि भवितुमर्हति। अन्तरीयं यद् वस्त्रं तस्मिन् अर्थे भवितुम् अर्हति। अतः अंतरे अंतरा वा शाटकाः इति तावत् अस्ति उपसंज्ञान शब्दस्य अर्थः। बुद्धमिदं। अंतरे अंतरा वा शाटकाः इति तावत् उपसंज्ञान शब्दस्य करण व्युत्पत्त्यायो हि अर्थः लब्धः। तम अर्थमादाय अंतरे अंतरा वा शाटकाः इति दत्तम्। हाँ, इदानीं माइक यच्छतु एभ्यः। माइक मध्ये वदतु। हाँ, पूर्वं भवद्भिः श्रोतव्यं, भवद्भिः उत्तरं दातव्यं। भवन्तः न दास्यन्ति तर्हि अहमस्मि। हाँ हाँ, तथापि तत्र एतत् सूत्रं तत्र बहिर्योगोपसंज्ञानयोः इत्यनयोः अर्थयोः तत्र अन्तर्शब्दस्य किं तत्र सर्वनामसंज्ञा जसि विकल्पेन क्रियते। एवञ्च तत्र अन्तर्शब्दस्य अन्य कुत्रापि अर्थः अस्ति। यदि क्रियते अन्तर्शब्दस्य मध्य अर्थः अस्ति चेत् तत्र अन्तरेण हरि सुखं, तत्र अन्तरात्मा मां हरि,
तत्र अन्तर्शब्दः नास्ति, तत्र अन्तरान्तरेण इति अव्ययरूपकम् अस्ति। तत्र एतदेव स्यात्, तत्र अन्तर्शब्दस्य जसि परे विकल्पेन सर्वनामसंज्ञा भवतु। तत्र बहिर्योगोपसंज्ञानयोः इत्यस्य का आवश्यकता? यदि यदि कुत्रापि अन्यत्रापि स्यात् तर्हि एतद् न दातव्यं बहिर्योगोपसंज्ञानयोः। तत्र यदि एतद् न दीयते चेत् कुत्र अतिव्याप्तिः इति मन्ये। प्रश्नं वदामि, तदेव तात्पर्यं चेत् उत्तरं दास्यामि, अन्यथा चेत् तर्हि पुनः वक्तव्यं। भवतां तात्पर्यं ये अन्तरशब्दस्य बहिर्योगरूपः अर्थः अथ च उपसंज्ञानरूपः अर्थः, एतत् अर्थद्वयं वर्तते, एतद्वयम् अर्थद्वयं वर्तते, तर्हि अन्तरम् इत्येव स्यात्, इत्येव सूत्रं स्यात्। अन्तरम् इत्येव सूत्रं स्यात्, बहिर् उपसंज्ञान एव अर्थः भवति, बहिर्योग एव अर्थः, तर्हि अन्तरे अन्तरावास अन्तरशब्दस्य जसि विकल्पेन सर्वनामता भविष्यत्येव, अन्तरे अन्तरावा गृहा अन्तरे साटका इति रूपद्वयं सिद्ध्यत्येव, बहिर्योग उपसंज्ञान ग्रहणं किमर्थम् इति भवतां मन्ये तात्पर्यं। हाँ कुत्र, हाँ मन्ये तदेव कि कुत्र तावत् अन्तरशब्दस्य 14 अर्थाः सन्ति। अन्तरशब्दस्य कति अर्थाः? 14 अर्थाः सन्ति। तर्हि एतौ द्वौ अर्थौ अपि विद्येते। अर्थद्वयं परित्यज्य सर्वेषु अन्येषु 12 अर्थेषु यदि अन्तरशब्दः विद्यते तर्हि तस्य सर्वनामसंज्ञा न भवति। तदर्थं तावत् बहिर्योग उपसंज्ञान पदस्य ग्रहणं कृतमस्ति सूत्रे। बुद्धम्? अन्तरशब्दस्य अन्ये अपि बहवः अर्थाः सन्ति, 14 अर्थाः सन्ति। 14 अर्थाः तर्हि 12 अर्थेषु अपि भवितुमर्हन्ति। तेषु अर्थेषु सर्वनामता मा भूत्, तदर्थमेव बहिर्योग इत्यस्य अथ च उपसंज्ञान पदस्य ग्रहणं कृतं। बुद्धम्? अन्यदर्थ अन्य 14 अर्थाख्ये अमरकोशादयः द्रष्टव्याः। 14 अर्थानां ज्ञानं कर्तुम् अमरकोशं पश्यन्तु, 14 अर्थाः आगमिष्यन्ति। हाँ किम्? द्वाभ्यां व्युत्पत्त्या नहीं, भिन्नस्य अर्थः भो यदा करणव्युत्पत्ति तदा कस्य उत्तरीयं वस्त्रं गृह्यते, यदा कर्मव्युत्पत्ति तदा अन्तरीयं वस्त्रं गृह्यते। बुद्धं? कर्मव्युत्पत्त्या पृथक् अर्थः, अन्तरीय वस्त्रार्थः। कर्मव्युत्पत्त्या बहिर्भूतं यद् वस्त्रमस्ति, अर्थात् उत्तरीयं यद् वस्त्रमस्ति तस्य अर्थस्य बोधः। बुद्धं? पृथक् पृथक् तावत् अर्थबोधो जायते। व्युत्पत्तिद्वयेन पृथक् पृथक् अर्थः बोध्यते। करणव्युत्पत्त्या पृथक् अर्थः, कर्मव्युत्पत्त्या पृथक् अर्थः। आम्, अग्रे पठन्तु। हाँ एक बार पृष्ठे ददातु। पृष्ठे अपि पृच्छति। मम कक्षायामेव बहवः प्रश्नाः भवन्ति। हाँ साधु। एतत् बुध्यते यद् मम कक्षायां सर्वे सावधानेन शृण्वन्ति। अस्मिन् सूत्रे उपसंज्ञानम् इत्यत्र कर्मव्युत्पत्तिः अस्ति उत करणव्युत्पत्तिरस्ति? कुत्र? उभयमस्ति। उभयम्। उभयव्युत्पत्त्या तावत् अन्तरीये अथ च उत्तरीये उभयविधात्मके अर्थे तावत् अत्र उभयविधात्मक अर्थः स्वीकृतः अस्ति। कर्णव्युत्पत्ति रूप लभ्य अर्थः, कर्मव्युत्पत्ति लभ्योपि अर्थः। हाँ अन्यस्य कस्यचित् अस्या अस्ति। अग्रे यच्छतु। किन्तु पाठयित्वा एव गमिष्यामि। प्रश्नाः भवतां समेषां स्युः तर्हि पूरयित्वा अथ च शब्दरत्नमपि पूरयित्वा एव गमिष्यामि। बहु भवेत् स्वल्पं। तत्र उपसंज्ञानग्रहणसामर्थ्यादेव बहिर्योग इत्यनेन ग्रहाणां ग्रहं गृहेषु अर्थेषु उपसंज्ञानग्रहणसामर्थ्यात् बहिर्योगशब्देन गृहा अर्थाः उच्यन्ते। अतः गृहे अर्थे यदा बहिर्योगः वर्तते तदानीमेव तस्य अन्तर्शब्दस्य बहिर्योगेन यदि सर्वनामसंज्ञा अन्तर्शब्दस्य भवति तर्हि उपसंज्ञानग्रहणसामर्थ्यात् गृहेषु अर्थेषु भवति।
अतः अंतरे अंतरा वा गृहा इति एव तावत् दीक्षितेन तावत् उदाहरणं दत्तम्। आम् तदेव अस्ति। सत्यम्। अन्यत् तर्हि अग्रे चलतु। पठतु भवती एव पठतु। पूर्वादिभ्यो नवभ्यो वा। अच्छा तो जातं किम्? उपसंज्ञानशब्दोऽपि उत्तरीयपरः करणव्युत्पत्त्योत्तरीयपरः कर्मव्युत्पत्त्या उत्तरीयपरः कर्मव्युत्पत्त्या अन्तरीयपरः एवं वक्तव्यं। तदेव अस्ति न, भिन्नं तु नास्ति। अरे कर्मव्युत्पत्त्या करणव्युत्पत्त्या उत्तरीयपरः कर्मव्युत्पत्त्या अन्तरीयपरः। तदेव तु उक्तं। भिन्नं कथम् उच्यते भो? कर्मव्युत्पत्त्या उत्तरीयपरः। येन आच्छादितः उपसंह्रियते आच्छाद्यते येन आच्छाद्यते अनेन उत्तरीयं न। जद आच्छाद्यते एतत् अंतरीयं वस्त्रं जद आच्छाद्यते एतत् आच्छाद्यते तर्हि तद् अंतरीयम् अस्ति। बुद्धम् एतत्? तदेव उच्यते। पृथक् कथम् उच्यते? तदेव कथं? पूर्वादिभ्यो नवभ्यो वा। जातम् इदानीम् इदं सूत्रं किञ्चित् अवशिष्यते नैव, सर्वं जातम्। इदानीं पूर्वादिभ्यो नवभ्यो वा। पूर्वादिभ्यो नवभ्यो वा इति सूत्रस्य अयम् अर्थः, पूर्वादयः ये नवशब्दाः सन्ति, पूर्वादयः ये नवशब्दाः सन्ति, तेषां शब्दानां पूर्वादिभ्यः नवभ्यः परेषां ङसिञोः स्मात् स्मिनौ वा स्तः इति सूत्रस्य अर्थः। सिद्धान्तकौमुद्याम् अयमेव अर्थः दत्तः कि पूर्वादयः ये नवशब्दाः सन्ति, पूर्वादयः नवशब्दाः के? पूर्व परावर दक्षिणोत्तर स्वमज्ञातिधनाख्यायाम् एते नवशब्दाः सन्ति। त्रिषु सूत्रेषु ये शब्दाः पठिताः सन्ति ते नवशब्दाः एव सन्ति। तर्हि नवशब्दाः पूर्वादिभ्यो नवभ्यो वा। पूर्वादिभ्यः नवभ्यः परयोः ङसिञोः वा स्मात् स्मिनौ स्तः विकल्पेन स्मात् स्मिनौ भवति। तर्हि पूर्वस्मात् पूर्वस्मिन्, परस्मात् परस्मिन्, स्वस्मात् स्वस्मिन्, स्वात् स्वस्मात्, स्वस्मिन् स्वे, पूर्वात् पूर्वस्मात्, पूर्वस्मिन् पूर्वे, अपरस्मात् अपरस्मात् अपरात्, अपरस्मिन् अपरे। स्वशब्दस्य तेन प्रकारेण स्वस्मात् अन्तरस्य इत्यादि प्रकारेण उदाहरणानि अवगन्तव्यानि। अत्रेदमवधेयम् एतत् सूत्रं जसषि इत्यत्रानुवृत्य वाक्यभेदेन व्याख्येयम्। वाछन्दसि इत्येतत् अमिपूर्व इत्यत्र यथा। अग्रे एवं च अष्टाध्याय्यां पूर्वापर इत्यादि त्रिसूत्री गतार्थेति महल्लाघवम्। इदानीम् उच्यते यत् एतत् यत् सूत्रमस्ति न, एतत् पूर्वादिभ्यो नवभ्यो वा इति एतत् सूत्रं वाक्यभेदेन जसि च इत्येव पठितव्यं। जसि च इत्येव पठितव्यं भवति चेत् तर्हि अष्टाध्याय्यां यानि त्रीणि सूत्राणि पठितानि सन्ति तेषां त्रयाणामपि सूत्राणाम् आवश्यकता नास्ति। कथम् आवश्यकता नास्ति? केषां त्रयाणां सूत्राणां? पूर्वपरावर दक्षिणोत्तर पराधराणि व्यवस्थायाम् असंज्ञायां समज्ञादिधनाख्यायाम् अन्तरं बहिर्योगोपसंज्ञानयो इति एतेषां त्रयाणां सूत्राणाम् आवश्यकता नास्ति इति कृत्वा महत् लाघवम् अस्ति। अतः वाक्यभेदेनैव तावत्
वाक्यभेदेनैव पूर्वादेभ्यो नवभ्यो वा इति वाक्यभेदेन तावत् जसि च जससि इत्यत्रैव पठित्वा एतत्त्रयं सूत्रं तावत् प्रत्याख्येयं तेन महत् लाघवं। तर्हि सूत्रं बुद्धमेतत् गणे तु अस्ति सूत्रे पूर्वपरावर दक्षिणोत्तर पराधराणि व्यवस्थायां संज्ञायां समज्ञाति धनाख्यायाम् अंतरं बहिर्योगोपसंज्ञानयो एतानि त्रीणि सूत्राणि कुत्र सन्ति सर्वादीनि सर्वनामानि इति गणेपि वर्तते। अथ च अष्टाध्याय्यामपि एतानि त्रीणि सूत्राणि सन्ति। एकस्मिन् दिने मया उक्तमासीत् ततः उपविश्य कि एतानि त्रीणि सूत्राणि अष्टाध्यायीस्थानि अपि सन्ति। अथ च गणेपि पठितानि सन्ति। गणे पठितानि सन्ति यानि तेषां प्रत्याख्यानं न क्रियते। जसि परे विकल्पेन सर्वनाम संज्ञा जसि परे एव सर्वनाम संज्ञा सर्वादीनि सर्वनामानि गणसूत्रे सर्वादीनि सर्वादि गणे पठितैः गणसूत्रैः जसि परे एव सर्वनाम संज्ञा न विद्यते। अनेन जसि परे जैः सूत्रैः अष्टाध्यायीस्थ सूत्रैः जसि परे सर्वनाम संज्ञा जसि परे विकल्पेन विधीयते। अष्टाध्यायीस्थ सूत्रैः अष्टाध्यायीस्थ जानि एतत् त्रीणि सूत्राणि सन्ति। कानि त्रीणि सूत्राणि? पूर्वपरावर एतानि त्रीणि सूत्राणि अष्टाध्यायीस्थानि एतानि त्रीणि सूत्राणि न कर्तव्यानि इति महत् लाघवम्। बुद्धमेतत् बुद्धं कथं लाघवं वदन्तु तर्हि बुद्धं चेत् वदन्तु। एतादृश अर्थं प्रकल्प्य यथा एकं सूत्रमस्ति वा छन्दसि एकं सूत्रमस्ति वा छन्दसि इत्यत्र इति एकं सूत्रमस्ति। तस्य वा छन्दसि इत्यनेन इदं सूत्रं कुत्र पठितं? प्रथमयो पुरुषवर्णः इति एतस्य अनन्तरं पठितं। तर्हि वा छन्दसि इत्यनेन किं क्रियते? वा छन्दसि इत्यनेन पूर्वसवर्णदीर्घः विकल्पेन विधीयते। छन्दसि पूर्वसवर्णदीर्घः अकः प्रथमाद्वितीययोः अचि छन्दसि विकल्पेन पूर्वसवर्णदीर्घो भवति। उदाहरणं किं? बाराही बाराह्यौ इति रूपद्वयं भवति। तथा गौर्यौ इति एकं लोके किं भवति? गौरी औ गौर्यौ। किन्तु छन्दसि किं भवति? बाराही औ वा छन्दसि विकल्पेन तावत् पूर्वसवर्णदीर्घः विधीयते। विकल्पेन पुरुषवर्णदीर्घः विधीयते तर्हि यदि पुरुषवर्णदीर्घः विधीयते तर्हि बाराही पुरुषवर्णदीर्घो न विधीयते चेत् बाराह्यौ। बुद्धमेतत्? प्रथमयो पुरुषवर्णः इत्यत्र पठितं यत् सूत्रमस्ति वा छन्दसि तस्य वाक्यभेदः क्रियते। अर्थात् तत्रापि वा छन्दसि एतत् सूत्रं भवेत् अच्च पुनः अमि पूर्वः इत्यत्रापि आगच्छति। तदेव सूत्रं वाक्यभेदेन अमि पूर्वः इत्यत्रापि सम्बध्यते चेत् तर्हि अपरः अर्थः आगच्छति। अपरः कः अर्थः आगच्छति? अपरः अर्थः यदा अमि पूर्वसवर्णदीर्घेन सम्बद्धः पूर्वसवर्णदीर्घः वा भवति छन्दसि। अमि पूर्व इत्यनेन सम्बध्यते चेत् अकः अम्यचि छन्दसि वा पूर्वरूपं भवति। समिं सम्यं समीधर अम इत्यवस्थायां समिं यदा वा छन्दसि इत्यनेन वाक्यभेदं कृत्वा यदा अमि पूर्व इत्यनेन सम्बन्धो भवति तर्हि सम्यम् इत्यपि रूपं यदा पूर्वरूपं भवति तर्हि समिम् इत्यपि समिं सम्यं। तदेव सूत्रं पुनः सम्प्रसारणेपि सम्बध्यते। गण सम्प्रसारणे इत्यत्रापि सम्बध्यते वाक्यभेदं कृत्वा वारं तत्रापि सम्बन्धः तथा च सम्प्रसारणेपि सम्बन्धः। सम्प्रसारणोपि छन्दस् विकल्पेन इज्यमानः यज्यमानः इति एतानि रूपाणि सिद्धानि भवन्ति। यथा वा छन्दसि इति सूत्रम् अमि पूर्वः प्रथमयो पुरुषवर्णः दीर्घः इत्यत्र पठिते सत्यपि अमि पूर्व इत्यत्र सम्बध्यते
पूर्वरूपस्यापि विकल्पः भवति, संप्रसारणेनापि संबध्यते संप्रसारणस्यापि विकल्पः भवति। तद्वत् पूर्वादिभ्यो नवभ्यो वा इत्यस्य तावत् जससि इत्यत्र सम्बद्धः। तर्हि जससि इत्यस्य यः अर्थः अस्ति स अर्थः भविष्यति अदन्तात् श्रमणाम्नः अदन्तात् श्रमणाम्नः विहितस्य जससि स्यात् इत्यपि अर्थः अस्ति। तथा च यदा पूर्वादिभ्यो नवभ्यो वा आगच्छति तर्हि पूर्वादिभ्यः नवभ्यः परस्य जसः स्थाने विकल्प पूर्वादिभ्यो नवभ्यो वा जससि इत्यत्रैव विकल्पेन सम्बद्धः। तर्हि पूर्वादिभ्यः नवभ्यः पूर्वादिभ्यः ये नव शब्दाः सन्ति तेभ्यः परस्य जसः सि वा स्यात्। तर्हि पूर्वे पूर्वाः, परे पराः, अपरे अपराः, स्वे स्वाहा, अंतरे अंतराः एतानि सर्वाणि रूपाणि सिद्धानि भवन्ति। बुद्धम् एतत्। तर्हि पूर्वादिभ्यो नवभ्यो अपूर्वादिभ्यो नवभ्यो वा तत्रापि पठितमस्ति न सिंहो अस्मात् स्मिनौ इत्यत्र। अतः न सिंहो अस्मात् स्मिनौ अर्थात् ङसः स्थाने अस्मादपि भविष्यति, ङीय स्थाने स्मिन्यपि भविष्यति। यतो हि सिंहो अस्मात् इत्यत्रापि पठितमस्ति, तर्हि जससि इत्यत्रापि पठितमस्ति। अतः नवभ्यः शब्देभ्यः परस्य जससि अपि विकल्पेन भविष्यति। तर्हि यानि रूपाणि इष्टानि भवन्ति तानि रूपाणि अपि सिद्धानि भविष्यन्ति। तथा च पूर्वात् पूर्वस्मिन् पूर्वे एतानि अपि रूपाणि सिद्धानि भविष्यन्ति। इति कृत्वा एतानि त्रीणि सूत्राणि न कर्तव्यानि इति महत् लाघवं जातं। बुद्धं किं न बुद्धं? किं इत्यस्य परं सूत्रमस्ति पूर्वादिभ्यो नवभ्यो वा। अतएव न सिंहो अस्मात् स्मिनौ इति सम्पूर्णम् अनुवर्तते। पूर्वादिभ्यो नवभ्यो वा इति सूत्रे न सिंहो अस्मात् स्मिनौ इति सम्पूर्णम् अनुवर्तते। अतएव अस्य पूर्वादिभ्यो नवभ्यो वा इति सूत्रस्य अर्थो भवति पूर्वादिभ्यः नवभ्यः परयोः न सिंहो अस्मात् स्मिनौ स्तः वा स्तः। अतएव तु अर्थः जायते न सिंहो अस्मात् स्मिनौ इति सम्पूर्ण सूत्रम् अनुवर्तते। अस्मात् कारणादेव तु अयम् अर्थः भवति। बुद्धम् एतत्। पुनः जससि तत्रापि वाक्यभेदः तद्वाक्यं तु अस्ति, पुनः वाक्यं भित्त्वा माने अपरं वाक्यभेदं माने अपरं वाक्यं प्रकल्प्य। वाक्यभेदम् अर्थात् अपरं वाक्यं पूर्वादिभ्यो नवभ्यो वा इति अपरं वाक्यं प्रकल्प्य जससि तत्रापि सम्बन्धः कर्तव्यः। तेन एतानि त्रीणि सूत्राणि न कर्तव्यानि, तेन महत् लाघवम् इति तावत् अस्ति दीक्षितस्य आशयः। हाँ, तर्हि पुनः प्रश्नम् आभूत्। अग्रे चलतु। हाँ, इदानीं बुद्धौ नागच्छति भाष्यकारेण उक्तः न वा दीक्षितेन प्रतिपादितं। भाष्य सम्मतः एव स्यात्, यतो हि भाष्यकारः वदति। भाष्यकारस्य तावत् वचनमस्ति, मया पूर्वमपि उक्तमासीत् यत् सूत्रभेदः अपाणिनीयत्वापत्तिर्दोषः यदि वक्षन्ति चेत् वक्तुं न शक्यते। यतो हि अच उपसर्गात् एतदेव तु बुद्धौ आदाय भवद्भिः प्रश्नः उपस्थापितः अपाणिनीयत्वापत्तिः तथा तथैव अत्रापि स्यात्। किन्तु तत्र अपाणिनीयत्वापत्तिदोषः वक्तुं शक्यते। अपाणिनीयत्वापत्तिदोषः नास्ति इति निराक्रियते मया। कथं नास्ति अपाणिनीयत्वापत्तिदोषः? एतादृशे स्थले दीक्षितेन यदि कल्पितं चेत् तादृशेषु स्थलेषु अपि अपाणिनीयत्वापत्तिर्दोषः नास्ति। कथम् इति चेत् तर्हि अच उपसर्गात् सूत्रे भाष्ये महाभाष्यकारेण उक्तं सूत्रभेदं तमुपाचरन्ति यत् तदेव सूत्रम् अन्यत् क्रियते भूयो वा यत् तदेव उपसंहृत्य लघु क्रियते तर्हि नासौ सूत्रभेदः इति महाभाष्यकारमादाय। तर्हि यदि लघु क्रियते तर्हि भाष्यस्य हार्दभावः तत्र आगच्छत्येव। अतः पाणिनीयत्वापत्तिः जतोत्तरं मुनीनां प्रामाण्यम् अर्थात् पाणिनेः तात्पर्यं कात्यायनयोः तात्पर्यं पतञ्जलौ वर्तते। इति कृत्वा अपाणिनीयत्वापत्तिरत्र दोषो नास्ति। बुद्धम्? अग्रे चलामः।
हाँ हाँ तथापि आरम्भं कृतम्। तथापि आरम्भं कृतम्। एतेन यत् भवति यत् पूर्वादिभ्यः नव एव सन्ति तथापि पूर्वादिभ्यो नवभ्यो वा इत्यस्मिन् सूत्रे तत्र न पूर्वादीनां नवानां सिद्धे सति तत्र नवभ्यो इति ग्रहणं कृतम्। अस्य प्रश्नस्य कः भाव सर्वे बुद्धं ए प्रश्नबुद्ध ए बाइक नीत्वा वदतु ए भवत्या प्रश्नबुद्ध न बुद्ध वदतु भवान् वदतु ध्यानेन श्रोतव्यं तर्हि। पूर्वादिषु पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायां तथा च सुमज्ञादिधनाख्यायाम् अन्तरं बहिर्योगोपसंज्ञानयोः एतेषु त्रिषु सूत्रेषु पूर्वादि नव एव सन्ति तथापि किमर्थं नव इति ग्रहणं कृतम्? पूर्वादीनां नवानामेव ग्रहणमस्ति तर्हि तत्र पूर्वादिभ्यो नवभ्यो वा इति नवभ्यः इति ग्रहणं कुतः इति। तत्र पूर्वादिभ्यः नवभ्यः यतोहि पूर्वादयः इति यदि उच्यते तत्र सर्वादिगणे अन्येपि शब्दाः सन्ति तेषामपि ग्रहणं स्यात् इति। अतः पूर्वादिभ्यः नवभ्यः इति यदा उच्यते तेन पूर्व इत्यारभ्य ये नवशब्दाः तेषामेव ग्रहणं भवति अतः नव इति वक्तव्यम्। तस्मात् पुनः तत्र त्रिसूत्रस्य आरम्भः कृतः पुनः तेनैव यद् तद् इत्यादीनामपि ग्रहणं स्यात् इति। एतस्य ग्रहणं स्यात् तत् जानामि परन्तु तत्र एतत् त्रिसूत्रं व्यर्थम् अस्ति पुनः एतत् त्रिसूत्रस्य आरम्भः कृतः एतेन तत्र पूर्वात् आरभ्य अन्तरपर्यन्तम् इति नव एव सन्ति इति ज्ञायते तत्र तस्मात् नव एव भवन्ति इति सिद्ध्यति। प्रश्नः उत्तरं वा हर्षिता कथं भवन्तः सर्वे न अग्रे न वा वदन्ति पृष्ठे परं गच्छतु। हर्षिता भवानेव वदेत् प्रश्नः कः? अनेन उक्तं यदत्र पूर्वादिभ्यो नवभ्यः अत्र नवभ्यः किमर्थम् उक्ता चेत् तस्य उत्तरं तु तेन दत्तम्। नवग्रहणस्य आवश्यकता नास्ति। नवग्रहणं न स्यात् नवानां बोधा कथं स्यात् तदेव उत्तरम्। अत्र आवश्यकता अस्ति क्षम्यताम्। हा इत्युक्ते तत्र सर्वेषां ग्रहणं स्यात् सर्वादय इत्युक्ते पूर्वेषु तेषां किमर्थं नास्ति इत्यद्यत् तेषां तर्हि ये पूर्वादयः ये सन्ति अस्मात् तेषामेव ग्रहणम् अत्र कृतमस्ति। अनेन कारणेन अत्र नवभ्यः इति उक्तं परञ्च इतोपि अन्येन प्रश्नं कृतं यत् अत्र ये अत्र सूत्रत्रयम् उक्तमस्ति ये तु तानि व्यर्थाः एव सन्ति तर्हि तेषाम् आरम्भः एव किमर्थः कृतं पाणिनिना तद् ज्ञातम्। बोलना चाह रहे हैं ये भी बोलना चाह रहे हैं बोलना चाह रहे हैं प्रश्नः तु एवमेव वर्तते न पूर्वादि नवशब्दः किमर्थं चेत् तत्र यद् सूत्रत्रयं वर्तते तत्र सूत्रत्रयेन एव नवशब्दस्य ग्रहणं जायते अतः नवप्रयोगः किमर्थं तु अस्य तु उत्तरं मतलब सा एव दत्तः यदि अत्र नवग्रहणं न चेत् तदानीं मतलब यद् अंतरशब्दात् परं ये शब्दाः सन्ति तेषामपि अस्मिन् विकल्पेन जायेत अतः नवशब्दः तु अवश्यमेव प्रयोक्तव्यः। अन्यः का इदानीं वच्मि श्रूयताम्। एवमस्ति अयं यो हि प्रश्नः उपस्थापितः स च प्रश्नः भाष्यकारेण स्वयमेव उपस्थापितः नायम् अस्य प्रश्नः अस्य बुद्धौ आगतः किन्तु महाभाष्यकारेण स्वयमेव जिज्ञासितः यत् पूर्वादिभ्यो नवभ्यो वा इति सूत्रे
एतानि एवं न परिकल्पितः भवतां किञ्चित् अन्यमस्ति तत् पक्षामि। महाभाष्यकारेण किमुक्तम् इदानीम् उच्यते पूर्वादिभ्यो नवभ्यो वा इत्यत्र नवग्रहणं किमर्थं यतो हि वयं जानीमः एव पूर्वपरावर्तक्षिणोत्तरपरादराणि व्यवस्थायाम् असंज्ञायाम् अस्मिन् सूत्रे पठिता सप्तशब्दाः सन्ति। स्वमज्ञातिधनाख्यायाम् इत्यत्र एकः स्वशब्दः पठितः अस्ति। अन्तरं बहिर्योगोपसंज्ञाने इत्यत्र एकः अन्तरशब्दः आहत्य नवैव शब्दाः वर्तन्ते। तर्हि नवैव शब्दाः यदि सन्ति तर्हि नवग्रहणं किमर्थम् इति महाभाष्यकारेण प्रश्नः उपस्थापितः। बुद्धम् एतेषां यो हि प्रश्नः स किञ्चित् अन्यदस्ति, किञ्चित् अन्यत् अर्थात् किञ्चित् ततः अन्यत् एतदेव अस्ति। यदा सूत्रमस्ति एतानि त्रीणि सूत्राणि सन्ति पूर्वपरावर्तदक्षिण अष्टाध्यायीस्थानि एतानि त्रीणि सूत्राणि सन्ति अर्थात् पूर्वपरावर्तदक्षिणोत्तर पराधराणि व्यवस्थायाम संज्ञायाम् इति सूत्रमस्ति। तथा च समज्ञातिधनाख्यायाम् इति सूत्रमस्ति। अन्तरं बहिर्योगोपसंज्ञानयोः इति सूत्रमस्ति। तदानीमेव ज्ञातुं शक्नुमः यत् नवशब्दाः सन्ति। तदानीम् इदानीं तु एतेषां त्रयाणां खण्डनं विहितं चेत् तर्हि नव एव सन्ति इति कथं जानीमः। अतः महल्लाघवं दीक्षितेन यदुक्तं तत् तावत् सम्यक् न प्रतीयते। यदि एतानि त्रीणि सूत्राणि पठितानि स्युः तदानीमेव नव भवन्ति। महाभाष्यकारस्य प्रश्नस्य तावत् प्रश्नः भवितुमर्हति। यदि सूत्रस्य खण्डनं चेत् त्रयाणां सूत्राणां खण्डनं चेत् तर्हि वक्तुं शक्यते किं नव एव गणसूत्रमस्ति। तर्हि गणसूत्रेणापि ज्ञातुं शक्यते किं गणसूत्रे यदि वयं पठामः तर्हि एतदेव आदाय श्रूयतां। तत्र महाभाष्यकारेण एतत् सर्वम् आदाय गणसूत्रमपि आदाय उत्तरं दत्तं। किं तु उत्तरं दत्तं तत् सावधानेन शृण्वन्तु भवन्तः। नवग्रहणस्य प्रयोजनं महाभाष्यकारेण उक्तं यत् अयं पूर्वादीनां यः पाठः स पाठः पूर्वः वर्तते परो वा। तदानीं तेन उक्तं कि एवमपि अस्ति यत् पूर्वं द्विजुष्मद् अस्मद् भवतु किम् इति तु अन्यत् कृतं माने समाधानार्थं कृतं। पूर्वं तावत् तेन किं कृतं कि पूर्वपरावर्तदक्षिणोत्तरपराधराणि व्यवस्थायां संज्ञायाम् अथ च समज्ञातिधनाख्यायाम् अन्तरं बहिर्योगोपसंज्ञानयोः इति कृतं। ततः प्राक् द्वि इत्यादीनां पाठः कृतः अस्ति। द्विजुष्मद् अस्मद् किम् एतस्मात् प्राक् कस्य पाठः द्विजुष्मद् अस्मद् भवतु किम्। तर्हि महाभाष्यकारेण उच्यते कि यदि नवग्रहणं क्रियते तर्हि एकं सूत्रमस्ति किं सर्वनां बहुभ्यो अद्वयादिभ्यः तर्हि द्वादिपर्युदासेन एतेषां पर्युदासः प्राप्नोति। द्वादिपर्युदासेन एतेषां प्रतिषेधो मा भूत्। तदर्थं तावत् एतेषां पाठः पूर्वं कर्तव्यः। यदि भाष्यकारेण जिज्ञासितं कि द्विजुष्मद् अस्मद् भवतु किं पूर्वपरावर्तदक्षिण एवं पाठः अस्ति अथवा पूर्वपरावर्तदक्षिणोत्तर तदनन्तरं द्विजुष्मद् अस्मद् किम् एतत् पाठः अस्ति। तदानीम् उक्तं द्विजुष्मद् अस्मद् किम् इति एतादृशः पाठः यदि क्रियेत तर्हि द्वादिपर्युदासेन प्रतिषेधः प्राप्नोति। अतः पूर्वादिभ्यो नवभ्यो वा इति तावत् पूर्वादिभ्यो नवभ्यो वा इति पाठः पूर्वः वर्तते। इति पाठः पूर्वः वर्तते। यदा पूर्वः पाठः तदानीं यदि नवग्रहणं न कुर्मः सूत्राणि तु एतानि तु त्रीणि सूत्राणि आवश्यकानि न स्युः। इदानीमेव उक्तं वाक्यभेदमादाय एतानि अष्टाध्यायीस्थानि त्रीणि सूत्राणि आवश्यकानि न
बुद्धमेतत् आवश्यकानि न सन्ति। अतः महाभाष्यकारेण तत्र उक्तं यदि पूर्वादिभ्यो नवग्रहणं न क्रियेत तर्हि इदानीं द्विजुष्मद् अस्मद् भवत् किम् एतेषामपि ग्रहणं स्यात्। एतेषां ग्रहणं मा भूत् तदर्थं तावत् नवग्रहणं कृतमस्ति। बुद्धं नवग्रहणं तावत् बोधयति यत् पूर्वपरावर्तदक्षिणोत्तरपरादराणि व्यवस्थायां संज्ञायां समज्ञादि धनाख्यायां अंतरं बहिर्योगोपसंज्ञानयो एक द्विजुष्मदस्मद् भवत् किम् एतादृशः पाठः अस्ति। नवग्रहणमेव ज्ञापयति। एक द्विजुष्मदस्मद् भवत् किम् पूर्वपरावर्तदक्षिणोत्तरपरादराणि व्यवस्थायां संज्ञायां समज्ञादि धनाख्यायां अंतरं बहिर्योगोपसंज्ञानयो एतादृशः पाठः नास्ति इति नवग्रहणं ज्ञापयति। एतादृशः पश्चात् पाठः अस्ति चेत् नवग्रहणस्य आवश्यकता नास्ति। नवग्रहणं ज्ञापयति यत् पूर्वादीनां पाठः पूर्वः अस्ति इति महाभाष्यकारेण उत्तरं दत्तं। बुद्धमेतत् महाभाष्यकारेण उक्तं नवग्रहणं ज्ञापयति यत् एते पूर्वादीनां पाठः पूर्वमस्ति, पश्चात् तस्य पाठः अस्ति इति एतत् सर्वमादाय तत्र उत्तरे एव तावत् भाष्यकारस्य आशय आगच्छति यत् एतानि त्रीणि सूत्राणि आवश्यकानि न। बुद्धमेतत् एतत् सर्वं तावत् अस्य प्रश्नस्य उत्तरं। बुद्धमेतत् इदानीम् अग्रे चलामः। किम् अवशिष्यते? पठतु, समाप्य एव गच्छामः। मूलं समाप्य शब्दरत्ने किम् अवशिष्यते तदपि यदि लघु अस्ति तर्हि समाप्य गच्छामः। अधिकश्चेत् तर्हि असमाप्य। इदानीं मूलं तु समापयन्तु। मूलं वदतु कः पठति? माइक कस्य पार्श्वे अस्ति भो? यस्य पार्श्वे माइक अस्ति सः पठेत्। एकशब्दस्य अष्टौ अर्थाः उक्ताः तत्र विशेषणमाह संख्यायाम् इति। अन्येषु शब्दसु तु वचनान्तरमपि स्यादेव एके एकेषाम् इति यथेति भावः। एक शब्दम् आश्रित्य वदति श्रीमान् भट्टोजी दीक्षितः यत् एक शब्दस्य अष्टौ अर्थाः सन्ति। के च ते अष्टौ अर्थाः? एकोऽन्यार्थे साधारणे समानेल्पे संख्यायां च प्रयुज्यते। अत्र सर्वादिगणे यस्य पाठः वर्तते स एक शब्दः संख्यायां वर्तते। संख्यायां विद्यमानः यः एक शब्दः स एक शब्दः सर्वनाम संज्ञकः। अन्येषु सप्तसु अर्थेषु विद्यमानस्य एक शब्दस्य सर्वनाम संज्ञा न भवति। सर्वनाम संज्ञा किं लिखितं? अन्येषु सप्तसु तु वचनान्तरमपि स्यादेव। वचनान्तरं सर्वनाम संज्ञा समेषां भवति, किन्तु संख्यायां ज अस्ति, संख्यायां ज वर्तते तस्य एकवचने रूपं भवति। संख्यायाम् एकत्र रूपमर्थम् उपस्थापयति। संख्यायां विद्यमानः एक शब्दः संख्यारूपमर्थम् उपस्थापयति। संख्यारूप अर्थ तस्य वर्तते। तथा च अन्येषु सप्तसु अर्थेषु विद्यमानः यः एक शब्दः स एक शब्दोऽपि सर्वनाम संज्ञकः अस्ति, किन्तु तस्य प्रयोगः द्विवचने बहुवचनेऽपि भवति इति तावत् श्रीमता दीक्षितेन विलिखितं। तत्सर्वम् आदाय लिखति। पठतु। किं लिखति? अन्येषु सप्तसु तु वचनान्तरमपि स्यादेव एके एकेषाम् इति यथेति भावः। वचनान्तरमपि स्यात् माने द्विवचनं बहुवचनमपि स्यात्, किन्तु संख्यायां यो हि एक शब्दः तस्य द्विवचने बहुवचने प्रयोगो न भवति इति एतत् सर्वम् आदाय एव तावत् श्रीमता भट्टोजी दीक्षितेन एतत् लिखितं। संख्यायाम् एक शब्दः तावत् एकवचने, अन्येषु सप्तसु अर्थेषु विद्यमानः एक शब्दः द्विवचने बहुवचनेऽपि प्रयुज्यते। अतः अनेके अनेके इति न, अतः एके इत्यादीनि रूपाणि सिद्धानि भवन्ति इति एतत् तावत् प्रतिपादितं। ततः परं समाप्तं। मूलमिदानीं समाप्तम्। इदानीं शब्दरत्ने तावत् अग्रिमायां कक्षायाम्। अस्तु, इदानीं धन्यवादः। यदि कस्यचित् प्रश्नश्चेत् वदेत्। यदि कस्यचित् प्रश्नः तु मध्ये मध्ये एव जातः प्रश्नः, तर्हि एतत् तावत् पिहितं भवेत्।